शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये भोः प्राणानायं याम् अमृतं ब्रह्मा भूद्भवस्वरो ममोपाक्ते समस्ते दुरिते क्षेद्वार श्री परमेश्वर आज्ञया परमेश्वर प्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव गौरीपतेः अङ्घ्रियुगं स्मरामि अद्य करिष्यमाणस्य कर्मणः आरम्भात् अवसानपर्यन्तं निर्विघ्नप्राप्तिसिद्ध्यर्थम् आदौ मङ्गलकरं विघ्नेश्वरपूजां करिष्ये आदौ मङ्गलकर विघ्नेश्वरपूजां करिष्ये अक्षतानुत्तरतो निरस्यामि सकलीकृत्य सामान्यर्घ्यं परिकल्प्य सामान्यार्घ्यधने चन्दने पुष्पे अक्षरैः निक्षिप्य प्रणवेन सप्तवारं सम्पूज्य धेनुमुद्रया मृदीकृत्य सामान्यार्घ्यधनेन हरिद्राबिम्बवस्त्रेण सम्प्रोक्ष्य नवकुण्ट्य षडुत्तासं सम्पूज्य ॐ गाम् अनन्ताय नमः धर्माय नमः ॐ गाम् ज्ञानाय नमः वैराग्याय नमः ॐ गाम् ऐश्वर्याय नमः पद्माय नमः पद्ममध्ये ॐ गं गणपत्यासनाय नमः ॐ गं गणपतिमूर्तये नमः करस्तकदलीचूतपनसेक्षकपित्तकम् बालसूर्यप्रभाकारं वन्दे बालगणाधिपम् ॐ ग्लां विद्यालयः नमः नेत्रेभ्यो नमः ॐ गणानां त्वा गणपतिं नमामहे कविन्द्रवीणामश्रवस्तमहेतराजं ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनम् ॐ ग्लां ग्लौं गं गणपतये नमः इति मूलेन आवाहनस्थापने सन्निधान सन्निरोधन तालत्रयदिग्बन्धने अवकुण्ठन धेनु पाशाङ्कुशविशेष नमस्कारामुद्रां च प्रदर्श्य पाद्याचमनाद्यानि दत्त्वा दिवसाराणि विधाय गन्धपुष्पादिभिरभ्यर्च्य पुष्पैः सम्पूज्य निग्रहानुग्रह परमशक्ति चैतन्य स्थैर्यार्थं महाशिवरात्रि महोत्सव महामंगल पुण्यकाले इदानीं नवमदिने अनुष्ठीयमान लोक कल्याणार्थं समस्तानां भक्तानां इष्टकाम्यार्थ प्रसादफल सिद्ध्यर्थं विशेषतः यौवनकीनां कुल आचार प्रकारेण उचितकाले विवाह प्राप्ति सिद्धिकरं समस्तविध लोक कल्याणार्थं भावनोद्वाह महामंगल कर्मणि आत्मद्रव्य स्थल शरीर शुद्ध्यर्थं यागशाला शुद्ध्यर्थं सर्वोपकरण शुद्ध्यर्थं शुद्ध्यर्थ शुद्धि पुण्याहवाचनं करिष्ये अक्षतानुत्तरतो निरस्याम् उपस्पृश्य गणेशाय प्रान्मुखार्घ्यं दत्त्वा स्वरदे संयोज्य शोभनार्थे क्षेमाय पुनरागमनाय च पुनः आद्यां पुनः वरुणकुम्भमस्त्रेण सम्प्रोक्ष्य नवकुण्ट्या षडुद्दासं सम्भूत्य अनन्ताय नमः धर्माय नमः ज्ञानाय नमः वैराग्याय नमः ऐश्वर्याय नमः पद्माय नमः पद्मस्योपरि कुम्भपृष्ठे ब्रह्मणे नमः ओम हां विष्णवे नमः रुद्राय नमः ओम हां नन्दिने नमः गंगायै नमः ओम हां महाकालाय नमः यमुनायै नमः ओम ह्रीं गंगायै नमः वरि यमुनायै नमः ह्रीं गोदावर्यै नमः ह्रीं नर्मदायै नमः वरि सिन्धवे नमः ओम ह्रीं ताम्रपर्ण्यै नमः समस्त पुण्यतीर्थेभ्यो नमः ओम हां वरुणासनाय नमः वरुणमूर्तये नमः नागपासधरं वृट्टं रत्नोगद्युति विग्रहं शशाङ्कधवलं ध्यायेत् वरुणं मकरासनम् ओम वरुणाय नमः दिव्यदेहाय नमः वरुणनेत्राभ्यां नमः इमं मे वरुणश्रुतिहवमत्या च मृडया वस्युराचके तत्त्वायामि ब्रह्मणा वन्दमानः शास्ते यजमानो हरिभिः अहेढमानो वरुणे हरोधिर्षगं समान आयुः प्रमोषि अस्मिन् कुम्भे वरुणं ध्यायामि आवाहयामि आवाहनस्थापने सन्निधान सन्निरोधन तालत्रयदिग्बन्धन अवकुण्ठन धेनु मकरमुद्रां दृश्य पाद्याचमनार्घ्यानि दत्त्वा दिवजाराणि विधाय गन्धपुष्पादिभिरभ्यर्च्य पुष्पैः सम्पूज्य ॐ वरुणाय नमः प्रजेदसे नमः ॐ स्वरूपिणे नमः ॐ अवापतये नमः ॐ तीर्थराजाय नमः मकरवाहनाय
वरुणाय नमः ओम हम पाशास्ताय नमः ओम जलाधिपतये नमः हर्षि अंबिका समेताय वरुणाय नमः नानाविध परिमलपत्रकुसुमानि समर्पयामि वरुणाय नमः धूपमाग्रामयामि वरुणाय नमः ज्ञानप्रदोयं दीपं दर्शयामि वरुणाय नमः हस्तप्रोक्षितकवचेनावकुण्ठित विशेष कदलीफलं निवेदयामि पश्चात् ताम्बूलं च समर्पयामि कर्पूरं प्रज्वाल्य ओम त्र्यंबकाय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् पर्याप्यानन्तरायाय सर्वस्वमोतिरात्रमुत्तमः भवति सर्वस्यात्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति हर नमः पार्वतीपतये हर हर महादेव मूलमन्त्रं यथाशक्ति जपित्वा तद्दशां ततो अङ्गानि च जपित्वा समर्प्यां गुह्यादिगुह्यं गोमत्रात्वं गृहाणास्मकुदं जपम् सिद्धिर्भवतु मे देव तत्प्रसादात् जलाधिपा प्रार्थनान् समर्प्य अक्षतान् विकीर्य अस्मिन्ने पुण्याः वाचन सर्गमणि सर्वेभ्यो ब्राह्मणेभ्यो नमः युवं वस्त्राणि पीवसा वसाथे युवोरच्छिद्रमन्तव असर्गाः अवातिरतमरुतानि विस्वर्तेन मित्रा वरुण सचेथे युवा सुवासाः परिवेत आगात् स उष्णेया भवति जायमानः तन्धीरासः कवय उन्नयन्ति स्वाधियो मनसा देवयन्तः सुमङ्गलीर्यं मधुरिमागुं समेत पश्यत सौभाग्यमस्ये धत्वायातास्थं विपरेदना ईशानः सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् हर नमः पार्वती पतये हर हर महादेव न्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यामि शम्भवे तुभ्यं ब्रह्मलोके जिगीषया विश्वम्भराः सर्वभूत साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि लोकानां तारणाय च देवस्य त्वा सवितुः प्रसवे अश्विनो बाहुभ्यां पूषो हस्ताभ्याम् सुमुहूर्तोऽस्तु भवन्तो महान्तो अनुगृह्णन्तु शुभमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु अर्घ्यजले माङ्गल्यम् अस्त्रेण सम्प्रोक्ष्य कवचेन अवकुण्ठ्य ॐ हां अनन्ताय नमः धर्माय नमः ॐ हां ज्ञानाय नमः वैराग्याय नमः ॐ हां ऐश्वर्याय नमः पद्माय नमः पद्मस्योपरि ॐ ह्रीं ॐ ह्रीं इच्छाशक्ति नमः ॐ ह्रीं ज्ञानशक्ति नमः ॐ ह्रीं क्रियाशक्ति नमः ॐ ह्रीं महालक्ष्म्यासनाय नमः महालक्ष्मीमूर्तये नमः वामदक्षिणहस्ताभ्यां धरति श्रीफलाम्बुजे हेमाभां सकटेपाभ्यां प्लाव्यमानमः श्रियम् ॐ ह्रीं महागौर्यासनाय नमः महागौरीमूर्तये नमः ॐ ह्रीं महागौर्यै नमः आवाह्यम् आवाहनादि सर्वोपचारे सम्पूज्य पाद्याचमार्गाणि दत्त्वा स्नानादिमुचाराणि विधाय वस्त्रगन्ध पुष्पात्कलङ्कृत्य पुष्पै सम्पूज्य ॐ ह्रीं माङ्गल्यदेव्यासनाय नमः ॐ ह्रीं माङ्गल्यदेवीमूर्तये नमः ॐ ह्रीं माङ्गल्यदेव्यै नमः सर्वोपचारपूजां समर्प्य
ఓం श्रीसुप्तजपं कुर्यात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्रवणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाग्निर्नुद मे गृहात् गन्धद्वारान्दुराधरुषा नित्यपुष्टाङ्गरीषिणीम् ईश्वरीगो सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् माङ्गल्यदेवताय नमः सर्वोपचार पूजां समर्पयामि धूपदीपनैवेद्य आराधिभिः सन्तोष्याम् वाद्यम् ఓం దశద్రవ్యసమాయుక్తః సుగంధం చ మనోహరः ఆగ్రేయः సర్వదేవానాం ధూపోయం ప్రతిగృహ్యతాం గుక్కులం వా ఘృతం వాపి గులం వా బిల్వధూపకం ఏవం ధూపం పరం శ్రేష్టం ఉత్తమం త విశిష్యతే ధూపప్రియో హి భగవాన్ దేవదేవ సదాశివः माङ्गल्यतन्तुना नेना लोकरक्षणहेतुना कण्ठे बध्नामि सुभगे वल्लीव शरदां शतम्
सुमङ्गलीर्यं मधुरिमागुं समेत पश्यत सौभाग्यमस्यै दत्त्वा याथास्तं विपरेतन सुमङ्गलीर्यं मधुरिमागुं समेत पश्यत सौभाग्यमस्यै दत्त्वा याथास्तं विपरेतन प्रजापतिस्त्रियां यशः मुष्कयोरदधात् सपम् कामस्य तृप्तिमानन्दं तस्याग्ने भाजयेहमा मोदः प्रमोद आनन्दः मुष्कयोर्निहितः सपः श्रुत्वेव कामस्य तृप्त्यानि दक्षिणानां प्रतिग्रहे मनसः चित्तमाकूतिं वाचः सत्यमशीमहि पशूना गोरूपमन्नस्य यशश्रीसृजतां मयि यथाहमस्य अतृभग्वस्त्रियै पुमानो यथा स्त्री तृप्यति भुगुंसि प्रिये प्रिया एवं भगस्य तृप्याणि यज्ञस्य काम्यः प्रियः ददामीत्यग्निर्वदति तथेति वायुराह तत् हन्तेति सत्यं चन्द्रमाः आदित्यः सत्यमामिति आपस्तत्सत्यमाभरन् यशो यज्ञस्य दक्षिणाम् असौ मे कामः समुद्यताम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः हर नमः पार्वतीपतये हर हर महादेव देवं प्रार्थ्य देवदेव जगन्नाथ जगदान्तकारण समृतोऽहमनुज्ञ देहि मे प्रभोति प्रार्थ्य संस्कृत्य वायुश्री वायुश्वर मूर्तिभ्यां नमः वायुश्री वायुश्वराभ्यां नमः अग्निं प्रज्वाल्य पूर्वे ब्रह्मणे नमः पश्चिमे विष्णवे नमः दक्षिणे उत्तराय नमः उत्तरे ईश्वराय नमः इंद्राय नमः अग्नये नमः यमाय नमः निरुतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः ईशान दक्षिणे ब्रह्मणे नमः नैऋत्युत्तरे विष्णवे नमः अग्निं प्रार्थ्यां सत्सर्वदेवताभ्यो नमः आद्यं संहितयाभिमन्त्रयां संरक्ष्यामगुण्ड्यां सत्योजाताय स्वाहा वामदेवाय स्वाहा अघोराय स्वाहा तत्पुरुषाय स्वाहा ईशानाय स्वाहा ओम सत्यदेवाभ्यां स्वाहा मे वामदेवघोराभ्यां स्वाहा ओम भद्रभ्यां भद्रहानाभ्यां स्वाहा हम मे सत्यदेवादेव तद्भयानेभ्यः स्वाहा
मूले पुरोहितं यज्ञस्य देवमृत्विजम् होतारं वृत्तधातामम् इषेत्वोर्चेत्वा वायवस्थोपायवस्थ देवो वस्सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे